अथ श्रीशिवरक्षास्तोत्रम् विनियोगः। ॐ अस्य श्रीशिवरक्षास्तोत्रमन्त्रस्य याज्ञवल्क्य ऋषिः श्रीसदाशिवः देवता अनुष्टुप् छन्दः। श्रीसदाशिवप्रीत्यर्थम् आत्मरक्षणार्थे शिवरक्षास्तोत्रजपे च पाठे विनियोगः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठे नरः। गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः। नयने मदनधवंशी कर्णो सर्पविभूषण। घ्राणं पातु पुरारार्तिः मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्धो विश्वधुरन्धरः। भुजौ भूभारसंहर्ता करौ पातु पिनाग्ध्रिका। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः। उरुमहेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फ पातु गणाधिपः। चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः। अथ फलश्रुति। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्या त्रैलोक्ये विचरन्ति ये दुरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपतेः। भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत्। प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। विनियोगः। ॐ अस्य श्रीशिवरक्षास्तोत्रमन्त्रस्य याज्ञवल्क्य ऋषिः श्रीसदाशिवः देवता अनुष्टुप् छन्दः। श्रीसदाशिवप्रीत्यर्थम् आत्मरक्षणार्थे शिवरक्षास्तोत्रजपे च पाठे विनियोगः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठे नरः। गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः। नयने मदनधवंशी कर्णो सर्पविभूषण। घ्राणं पातु पुरारार्तिः मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्धो विश्वधुरन्धरः। भुजौ भूभारसंहर्ता करौ पातु पिनाग्ध्रिका। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु
कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फ पातु गणाधिपः चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः। अथ फलश्रुति एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्या त्रैलोक्ये विचरन्ति ये दुरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। विनियोगः ॐ अस्य श्रीशिवरक्षास्तोत्रमन्त्रस्य याज्ञवल्क्य ऋषिः श्रीसदाशिवः देवता अनुष्टुप् छन्दः। श्रीसदाशिवप्रीत्यर्थम् आत्मरक्षणार्थे शिवरक्षास्तोत्रजपे च पाठे विनियोगः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकम् शिवं ध्यात्वा दशभुजं शिवरक्षां पठे नरः। गङ्गाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनधवंशी कर्णो सर्पविभूषण घ्राणं पातु पुरारार्तिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धो विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाग्ध्रिका हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फ पातु गणाधिपः चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः। अथ फलश्रुति एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्या त्रैलोक्ये विचरन्ति ये दुरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। विनियोगः ॐ अस्य श्रीशिवरक्षास्तोत्रमन्त्रस्य याज्ञवल्क्य ऋषिः श्रीसदाशिवः देवता
अनुष्टुप् छन्दः श्रीसदाशिवप्रीत्यर्थम् आत्मरक्षणार्थे शिवरक्षास्तोत्रजपे च पाठे विनियोगः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनधवंशी कर्णो सर्पविभूषण घ्राणं पातु पुरारार्तिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धो विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाग्ध्रिका हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फ पातु गणाधिपः चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः। अथ फलश्रुति एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्या त्रैलोके विचरन्ति ये दुरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। विनियोगः ॐ अस्य श्रीशिवरक्षास्तोत्रमन्त्रस्य याज्ञवल्क्य ऋषिः श्रीसदाशिवः देवता अनुष्टुप् छन्दः श्रीसदाशिवप्रीत्यर्थम् आत्मरक्षणार्थे शिवरक्षास्तोत्रजपे च पाठे विनियोगः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनधवंशी कर्णो सर्पविभूषण घ्राणं पातु पुरारार्तिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धो विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाग्ध्रिका हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वरः पातु
जानुनि जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फ पातु गणाधिपः चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः। अथ फलश्रुति एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्या त्रैलोक्ये विचरन्ति ये दुरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। विनियोगः ॐ अस्य श्रीशिवरक्षास्तोत्रमन्त्रस्य याज्ञवल्क्य ऋषिः श्रीसदाशिवः देवता अनुष्टुप् छन्दः। श्रीसदाशिवप्रीत्यर्थम् आत्मरक्षणार्थे शिवरक्षास्तोत्रजपे च पाठे विनियोगः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठे नरः। गङ्गाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनधवंशी कर्णो सर्पविभूषण घ्राणं पातु पुरारार्तिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धो विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाग्ध्रिका हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वरः पातु जानुनि जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फ पातु गणाधिपः चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः। अथ फलश्रुति एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्या त्रैलोक्ये विचरन्ति ये दुरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। विनियोगः ॐ अस्य श्रीशिवरक्षास्तोत्रमन्त्रस्य याज्ञवल्क्य ऋषिः श्रीसदाशिवः देवता अनुष्टुप् छन्दः। श्रीसदाशिवप्रीत्यर्थम् आत्मरक्षणार्थे शिवरक्षास्तोत्रजपे च पाठे विनियोगः।
चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठे नरः गङ्गाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनधवंशी कर्णो सर्पविभूषण घ्राणं पातु पुरारार्तिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धो विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाग्ध्रिका हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फ पातु गणाधिपः चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः अथ फलश्रुति एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्या त्रैलोके विचरन्ति ये दुरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। इति श्री याज्ञवल्क्य प्रोक्तं शिवरक्षा स्तोत्रं सम्पूर्णम्।